संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम्। मम नाम रमेशकुमार पाण्डेयः। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य कुलपतिः। अद्य अस्मिन् पाठे ध्वन्यालोकस्य चतुर्थोद्योतः अर्थानन्त्यं संवादश्च विषयम् अधिकृत्य वयं चर्चां कुर्मः। अत्र पाठ्यांशतत्त्वानि भवन्ति अचेतनानां भावानाम् अर्थानन्त्यं, काव्ये नवत्वविरोधखण्डनं, संवादविवेचनं च। अत्र ये विषयाः प्रतिपादनीयाः सन्ति तेषु अचेतनानां भावानाम् अर्थानन्त्यं, देशभेददिशा नानात्वं, कालभेदात् नानात्वं, स्वालक्षण्यभेदात् काव्ये नवत्वविरोधखण्डनम्, उक्तिवैचित्र्यम्, अवस्थादिदिशा, वाच्यानां विनिबन्धनं रसाश्रयेणैव शोभते, सत्कवीनां कृते औचित्योपदेशः, संवादविवेचनं, कवीन् प्रति प्रेरणा सत्कामना च। तत्र आदौ प्रस्तावना प्रस्तूयते। सप्तमे पाठेपि अर्थानन्त्यम् अधिकृत्य बहुविचारः प्रवर्तितः। तस्यैव अवशिष्टो भागो अत्र प्रस्तूयते। अचेतनानाञ्च भावानाम् आरम्भादि अवस्थाभेदभिन्नानाम् एकैकशः स्वरूपम् उपनिबद्धमानम् आनन्त्यमेव उपयाति। यथा हंसानां निनदेषु यैः कवलितैः रासज्यते कूजता, मन्यः कोऽपि कषायकण्ठलुठनात् आघर्घरो बिभ्रमः। ते सम्प्रत्यकठोरवारणवधू दन्ताकुरस्पर्धिनो निर्याताः कमलाकरेषु विशनी कन्दाग्रिमग्रन्थयः। एवम् अन्यत्रापि दिशा अनया अनुसर्तव्यम्। अचेतनानां भावानां पदार्थानाम् आरम्भाद्यवस्थाभेदभिन्नानाम् उत्पत्त्यादिदशाविशेषभिन्नानां चेतनानां पदार्थानां तु आरम्भादयो दशा एव, न तु वयो युवावस्था वा उदाहरति। हंसानाम् इत्यादि कश्चिदारम्भावस्थं विशनीकन्दाग्रं वर्णयति। यैः कवलितैः आस्वादितैः सद्भिः कूजतां स्वं कुर्वतां हंसानां कषायकण्ठे मधुरकण्ठे लुठनात् संयोगात् कोऽपि विलक्षणरमणीयः आघर्घरः ईषद्घर्घरध्वनिमयो बिभ्रमो विलासः आसज्यते योज्यते। सम्प्रति ते अकठोरस्य नूतनस्य अतिएव कोमलस्य वारणवध्वा करेण्वाः दन्ताकुरं स्पर्धन्ते तदिव भान्ति। इत्येवं शीला विलासिन्यः कमलिन्यः कन्दस्य अग्रिमाः प्रथमा ग्रन्थयो नूतनाङ्कुरप्ररोहरूपाः कमलाकरेषु निर्याताः प्रकटिताः। विवसनीरूपा चेतनपदार्थस्य पूर्वं कविभिः अनेकधा वर्णनं व्यधायि। यत् तदङ्कुरावस्थापन्नस्वरूपवर्णनं तन्नितराम् अपूर्वतां भजते। अनया दिशा अनेन विधिना अन्यत्रापि अनेकेष्वपि अचेतनपदार्थेषु अनुसर्तव्यम्। देशभेदान्नानात्वम् अचेतनानां तावत् यथा वायूनां नानादिग्देशचारिणाम् अन्येषामपि सलिलकुसुमादीनां प्रसिद्धमेव, चेतनानामपि मानुष पशुपक्षिप्रभृतीनां ग्रामारण्यसलिलादि समेधितानां परस्परं महान् विशेषः समुपलक्ष्यत एव। स च विविच्य यथा यथम् उपनिबद्धमानः तथैवानन्त्यम् आयाति। तथा हि मानुषाणामेव तावत् दिग्देशादिभिन्नानां ये व्यवहारव्यापारादिषु विचित्राः विशेषाः तेषां केनान्तः शक्यते गन्तुं। विशेषतो योषिताम् उपनिबध्यते च तत्सर्वं सुकविभिर्यथा प्रतिभं
अवस्थाभेदप्रकारान् निरूप्य देशभेदात् वाच्यस्य आनन्त्यं विचारयति। अचेतनानां यथा वायूनां नानादिग्देशचारिणां नानादेशेषु चरन्तीत्येवं शीलानां परस्परं महान् विशेषः स्वरूपवैविध्यं भवति। अतः यथा यथं वर्णितं सन् अनन्तरूपतां प्राप्नोति। दिग्देशादिभिन्नानां जनानां व्यवहारव्यापारादिषु यद्वैशिष्ट्यं तत् केनान्तः शक्यते गन्तुं। विशेषतो योषितां तासां देशभेदेनापि विभ्रमादयो अनन्ता भवन्ति इत्याशयः। तथापि सुकविभिः सर्वमेव तत् यथा प्रतिभं प्रतिभानुसारेण उपनिबध्यते वर्ण्यते। कालभेदाच्च नानात्वं यथर्तुभेदात् दिग्व्योम सलिलादीनाम् अचेतनानां चेतनानां चौत्सुक्यादयः कालविशेषाश्रयिणः प्रसिद्धा एव। कालभेदादपि अनेकरूपत्वं भवति। यथा वसन्तर्तु कालविशेषम् आश्रित्य वर्षर्तुमाश्रित्य वा सम्भवति। कालभेदात् दिक् आकाशजलादिवर्णनं तद्वर्णने च चेतनानामपि आश्रयमुखेन औत्सुक्यादिनिरूपणं प्रसिद्धमेव। स्वालक्षण्यप्रभेदाच्च सकलजगद्गतानां वस्तूनां विनिबन्धनं प्रसिद्धमेव। तच्च यथावस्थितमपि तावत् उपनिबद्धमानमनन्ततामेव काव्यार्थस्य आपादयति। अत्र केचिद् आचक्षीरन् यथा सामान्यात्मना वस्तुनि वाच्यतां प्रतिपद्यन्ते न विशेषात्मना तानि हि स्वयम् अनुभूतसुखानां सुखादीनां तन्निमित्तानां च स्वरूपम् अन्यत्र आरोपयद्भिः स्वपरानुभूतरूपसामान्यमात्राश्रयेण उपनिबध्यन्ते कविभिः न हि तैः अतीतम् अनागतं वर्तमानञ्च परिचितादिस्वलक्षणं योगिभिरिव प्रत्यक्षीक्रियते। सामान्यं सर्वप्रतिपत्तिसाधारणं परिमितत्वात् पुरातननानामेव गोचरीभूतं तस्याः विषयानुपपत्तेः। अतएव प्रकारविशेषो यैः अद्यतनैः अभिनवत्वेन प्रतीयते तेषाम् अभिमानमेव भणितीकृतं वैचित्रमात्रम् अत्रास्तीति स्वलक्षणमेव स्वालक्षण्यं स्वव्यक्तिमिति यावत्। यथावस्थितमपि तद्वस्तु गतस्वव्यक्तित्वानुसारमपि वस्तूनि पदार्थाः सामान्यात्मना सामान्यरूपेण अनेकानुगतजातिरूपेणेति यावत् वाच्यतां प्रतिपद्यन्ते संकेतविषयतां प्राप्नुवन्ति। न विशेषात्मना न व्यक्तिगतरूपेण तानि वस्तूनि पदार्थाः इत्यर्थः। सुखादीनां भावानां तन्निमित्तानां ऋतुमाल्यादीनां तत्सुखादिनिमित्तभूतानां विशेषात्मना अन्यत्रारोपयद्भिः अन्यत्र कल्पयद्भिः स्वपरानुभूतरूपसामान्यमात्राश्रयेण स्वानुभूतानां पराभूतानां यत् सामान्यं तदेव विशेषान्तररहितमेव तन्मात्रं तस्याश्रयेण विशेषशून्यसामान्यस्य आश्रयेण उपनिबध्यन्ते वर्ण्यन्ते। तैः कविभिः परिचित्तादिस्वलक्षणं परकीयचित्तादिस्वरूपम् अनुभवितुं योग्यम् अनुभाव्यं सुखादि अनुभावयति इत्यनुभावकं तत्साधनीभूतं वस्तु तयोर्यत् सामान्यं तत्सर्वं प्रतिपत्तिसाधारणम् अखिलज्ञातृबुद्धिविषयी भूतं परिमितत्वात् परिच्छिन्नत्वात् नियतत्वाच्च तथा तेन प्रकारेण सामान्यस्यावगतचरत्वेन नास्य विषयस्य काव्यार्थनवनवीभावस्य अतएव अर्थसामान्यस्य पूर्वं प्राचीनैर्वर्णितत्वादेव स वाच्यानन्तरूपः। अत्र केवलं
भणिति कृतम् उक्तिजनितं वैचित्र्यमिति केचित् आचक्षीरन् इति पूर्वेण सम्बन्धः। तात्पर्यमिदं यत् यथा योगिनो योगबलेन अतीतम् अनागतं वर्तमानं च परकीयचित्तादिवस्तु प्रत्यक्षीकुर्वन्ति न तथा कवयो भूतभविष्यद्वर्तमान पदार्थास्तद्विशेषाकारेण प्रत्यक्षीकर्तुं शक्नुवन्ति। तस्मात् कवयः सामान्याकारेणैव त्रैकालिकपदार्थावगमं कुर्वन्ति। एवं च तत्पदार्थसामान्यं परिमितत्वात् प्राचीनैर्वर्णितमेव। तस्मात् अद्यतनकविकाव्यार्थानन्त्यं न कथमपि सम्भवेत्, केवलं तत्रोक्तिवैचित्र्यमेव वर्तते। तस्मात् स्वालक्षण्यप्रभेदप्रयुक्तविशेषः काव्यार्थानन्त्यप्रयोजक इति न यथार्थं वच इति। तत्रोच्यते यत्तूक्तं सामान्यमात्राश्रयेण काव्यप्रवृत्तिस्तस्य च परिमितत्वेन प्रागेव गोचरीकृतत्वान् नास्ति नवत्वं काव्यवस्तूनाम् इति। तद् अयुक्तं, यतो यदि सामान्यमात्राश्रित्य काव्यं प्रवर्तते किं कृतस्तर्हि महाकविनिबध्यमानानां काव्यार्थानाम् अतिशयः। वाल्मीकिव्यतिरिक्तस्य अन्यस्य कविव्यपदेश एव वा सामान्यव्यतिरिक्तस्य अन्यस्य काव्यार्थस्य अभावात् सामान्यस्य चादिकविनैव प्रदर्शितत्वात् उक्तिवैचित्र्यात् नैष दोष इति चेत् किमिदम् उक्तिवैचित्र्यम्? उक्तिर्हि वाच्यविशेषप्रतिपादितवचनं। तद्वैचित्र्ये कथं न वाच्यवैचित्र्यं? वाच्यवाचकयोः अविनाभावेन प्रवृत्तेः वाच्यानां च काव्ये प्रतिभासमानानां यद्रूपं तत्तु ग्राह्यविशेष अभेदेनैव प्रतीयते। तेनोक्तिवैचित्र्यवादी वाच्यवैचित्र्यम् अनिच्छताप्यवश्यमेव अभ्युपगन्तव्यं। तदयमत्र संक्षेपः। वाल्मीकिव्यतिरिक्तस्य यद्येकस्यापि कस्यचित् इष्यते प्रतिभानन्त्यं तत्तदानन्त्यमक्षयम्। अत्र यदुक्तं यत् सामान्यमात्राश्रयेण काव्यरचना भवति तच्च सामान्यं ज्ञानं पूर्वमेव कृतं यत् परिमितं विद्यते, अतः काव्यवस्तुषु कथं नावीन्यं भवितुमर्हति इत्यारोपस्य समाधानम् आचार्यः करोति। एतन्नोचितं, यतोहि यदि सामान्यमात्राश्रयेण काव्यं रच्यते तर्हि महाकविभिः प्रणीतानां काव्यार्थानां श्रेष्ठत्वं किमाश्रित्य भविष्यति? अथवा वाल्मीकिम् अपहाय कस्यचिदन्यस्य कवेर्नाम किमाधृत्य भविष्यति? यतोहि सामान्यातिरिक्ते अर्थे न कापि काव्यार्थता, तथा च सामान्यस्य प्रदर्शनम् आदिकविना वाल्मीकिना कृतमेव। यद्येवमुच्यते यत् उक्तिवैचित्र्यकारणादयं दोषो न भविष्यति, तर्हि किं नाम उक्तिवैचित्र्यं? वाच्यविशेषस्य प्रतिपादकं वचनम् उक्तिः अस्ति। तदा उक्तौ वैचित्र्ये सति वाच्ये वैचित्र्यं कथं न स्यात्? यतोहि वाच्यवाचकयोः अविनाभावेन प्रवृत्तिर्भवति। काव्ये प्रतिभासितानां वाच्यानां यत् स्वरूपं तद्ग्राह्यविशेषेण प्रत्यक्षादिप्रमाणेन गृहीते अभिन्नरूपेण प्रतीयते। अतः उक्तिवैचित्र्यं स्वीकुर्वाणा अनिच्छन्तोपि वाच्यवैचित्र्यं स्वीकरिष्यन्त्येव। अतो विषयेऽस्मिन् अयं सारांशः। वाल्मीकिभिन्नस्य यदि एकस्यापि कस्यचित् कवेः काव्यार्थेषु प्रतिभा नवनोन्मेषशालिनी प्रज्ञा इष्टा, तर्हि तस्याः प्रतिभायाः आनन्त्यं कुत्रापि न क्षीणतां यास्यति। किञ्च उक्तिवैचित्र्य यत्काव्यनवत्वे निबन्धनमुच्यते तदस्मन् पक्षानुगुणमेव। यतो यावान् काव्यार्थानन्त्यभेदहेतुः प्रकारः प्राक् प्रदर्शितः स सर्व एव पुनरुक्तिवैचित्र्यात् द्विगुणताम् आपद्यते।
यश्चायम् उपमाश्लेषादिरलङ्कारवर्गः प्रसिद्धः स भणितिवैचित्र्यात् उपनिबध्यमानः स्वयमेव अनवधिर्धत्ते पुनः शतशाखतां। भणितिश्च स्वभाषाभेदेन व्यवस्थिता सती प्रतिनियतभाषा गोचरार्थवैचित्र्यनिबन्धनं पुनरपरं काव्यार्थानाम् आनन्त्यम् आपादयति। यथा ममैव महमह इति भणन्त उवज्जति कालो जणस्य तोयणदेव जणद्दण गोवरो भूदि मणसो। मम मम इति भणतो व्रजति कालो जनस्य तथापि न देवो जनार्दनो गोचरो भवति मनसः। इत्थं यथा यथा निरूप्यते तथा तथा न लभ्यते अन्तः काव्यार्थानां। यदि उक्तिवैचित्र्यं काव्यस्य नूतनत्वे निबन्धनं निमित्तं हेतुः उच्यते तदास्मत्पक्षस्य अनुगुणमेव अनुकूलमेव। यतो काव्यस्यर्थस्य आनन्त्य भेदहेतुप्रकारः अवस्थादेशकालादिः पूर्वं प्रदर्शितः स भूयो भूयो पुनरुक्तिवैचित्र्यात् द्विगुणत्वं प्राप्नोति। यश्चायम् उपमाश्लेषादिरलङ्कारसमूहः प्रसिद्धभणितिवैचित्र्यात् उक्तिवैचित्र्यात् अनवधिः अनन्तः संकरसंसृष्टिसम्बन्धैः इत्याशयः शतशाखताम् अनन्तप्रकारतां प्राप्नोति। येऽमी उपमाश्लेषप्रभृतयः अलङ्काराः ते स्वतो अनन्तप्रकाराः। तथा हि उपमैका निभ तुल्य छल प्रतिम प्रतिसमान सदृश नीकाश संकाशादिभिः उक्तिभिः निबध्यमाना विचित्रा भवति। भणितिः उक्तिः स्वभाषाभेदेन व्यवस्थिता प्रयुक्ता सती भाषायां दृश्यमानेनार्थवैचित्र्येण काव्यार्थेषु भिन्नप्रकारकम् आनन्त्यं जनयति। यथा आनन्दवर्धनाचार्यस्य भणितिः यद्यपि मम जनार्दन इति भणतो जनस्य काले व्रजति आयुर्व्यत्येति तथापि देवो जनार्दनः तस्य मनसो गोचरो मनोविषयो न भवति। एवं पूर्वोक्तविधिना यथा यथा येनावस्थादेशादिभेदप्रकारेण निरूप्यते तथा तथा काव्यप्रतिपाद्यवाच्यार्थानाम् अन्तः इयत्ता न लभ्यते प्राप्यते। इदं तूच्यते अवस्थादिविभिन्नानां वाच्यानां विनिबन्धनं यत्प्रदर्शितं प्राक् भूम्नैव दृश्यते लक्ष्ये न तच्छक्यमपोहितुं तत्तु भाति रसाश्रयात्। किन्तु एतावद्विशेषरूपेण कथनीयम् अस्ति। अवस्थादिदिशा विभिन्नवाच्यार्थानां योजना पूर्वं प्रदर्शिता काव्येषु बहु दृश्यते। तामारोहितुं न शक्यते। सा तु रसाश्रयेणैव शोभते। तदिदमत्र संक्षेपेणाभिधीयते सत्कवीनाम् उपदेशाय। रसभावादिसम्बद्धा यद्यौचित्यानुसारिणी अन्वीयते वस्तुगतिर्देशकालादिभेदिनी तत् का गणना कवीनाम् अन्येषां परिमितशक्तीनां वाचस्पतिसहस्राणां सहस्रैरपि यत्नतः निबद्धा सा क्षयं याति प्रकृतिर्जगतामिव। तथा हि जगत्प्रकृतिरतीतकल्प परम्पराविर्भूत वस्तु प्रपञ्चा सती पुनरिदानीं परीक्षीणा पदार्थनिर्माणशक्तिरिति न शक्यते अभिधातुं। तद्वदेव इयं काव्यस्थितिः अनन्ताभिः कविमतिभिः उपभुक्ता अपि नैदानीं परिहीयते प्रत्युत नवनवाभिर्व्युत्पत्तिभिः परिवर्धते। पूर्वविवेचनस्य सारांशः सत्कवीनाम् उपदेशभावनया आनन्दवर्धनेन प्रस्तूयते। यदि औचित्यानुसारिणी औचित्यम् अनुसरन्ती रसभावादिसम्बद्धा रसभावादिव्यञ्जिका देशकालादिभेदिनी देशकालादिभेदभिन्ना वस्तुगतिः वाच्यार्थपरम्परा अन्वीयते अनुश्रीयते काव्ये निवेश्यते तदा परिमितशक्तीनां स्वल्पप्रतिभाजुषाम् अन्येषां सामान्यकवीनां गणनैव
कथैव का स्वयं वाचस्पतिसहस्राणां वाचस्पतीनां सहस्राणि तेषामपि सहस्राणि तैरपि कोटिसंख्याकैः वाचस्पतिभिः इत्यर्थः। यत्नतो निबद्धापि सप्रयासं योजितापि वस्तुगतिः काव्यनिबद्धवाच्यार्थपरम्परा जगतां प्रकृतिरिव प्रधानाख्यमूलकारण शक्तिरिव क्षयम् अवसानं नैति न याति। यथा विगतकल्पपरम्परायां विचित्रं वस्तुप्रपञ्चं प्रकटयन्ती मूलप्रकृतिः सम्प्रत्यपि क्षीणशक्तिर्न विद्यते, तथैव काव्यस्थितिरपि अनन्तकविभिः उपभुक्तापि सम्प्रति न क्षीणास्ति। सा नवनवाभिर्व्युत्पत्तिभिः वर्धमाना विद्यते। कवीनां काव्यवर्णनेषु संवादाः भवन्तीति प्रतिपादयितुम् उच्यते। इत्थं स्थितेऽपि संवादास्तु भवन्त्येव बाहुल्येन सुमेधसां, किन्तु नैकरूपतया सर्वे ते मन्तव्या विपश्चिता। इत्थं स्थितेऽपि अवस्थादेशकालादि भेदविशेष कृतानन्त्येऽपि सुमेधसां सुमेधाविनां कवीनां काव्येषु संवादाः समानरूपकथनानि बाहुल्येन भूयिष्ठं भवन्त्येव इति नात्राश्चर्यं। यत् एतद् स्थितं सिद्धं यत् मेधाविनां सुमेधसां बुद्धयः संवादिन्यः समानविचाराः भवन्ति, किन्तु ते सर्वे संवादाः समानवचनानि विपश्चिता विदुषा एकरूपतया एकाकारत्वेन न मन्तव्याः। कथमिति चेत् संवादो ह्यन्यसादृश्यं तत्पुनः प्रतिबिम्बवत् आलेख्याकारवत्तुल्य देहिवच्च शरीरिणां। संवादो हि काव्यार्थस्य उच्यते। यद् अन्येन काव्यवस्तुना सादृश्यं तत्पुनः शरीरिणां प्रतिबिम्बवत् आलेख्याकारवत् तुल्यदेहिवच्च त्रिधा व्यवस्थितं। किञ्चित् काव्यवस्तु वस्त्वन्तरस्य शरीरिणः प्रतिबिम्बकल्पम्, अन्यत् अलिख्यप्रख्यम् अन्यतुल्येन शरीरिणा सदृशं। कथं ते संवादा एकरूपतया न मन्तव्या इत्यत्र हेतुं दर्शयति। संवादो हि नाम अन्येन काव्यार्थेन सादृश्यं समानुरूपत्वं, तदन्यसादृश्यं च पुनः शरीरिणां सादृश्यमिव त्रिविधं भवति। तत्रैकं प्राणिनां प्रतिबिम्बवत् जलदर्पणादिपतितप्रतिच्छायावत्, द्वितीयं तेषाम् आलेख्याकारवत् आलेख्यं भित्त्यादौ लिखितं यच्चित्रं तदाकारवत् तद्रूपवत्, तृतीयञ्च तेषां तुल्यः स्वसदृशो योन्यो देही तद्वत् तदेव वृत्तौ सुस्पष्टतया सरलभाषया च आचार्येण प्रतिपादितं। पुनः कवीन् उपदिशन्नाह तत्र पूर्वमनन्तात्म तुच्छात्म तदनन्तरं तृतीयं तु प्रसिद्धात्म नान्यसाम्यं त्यजेत् कविः। तत्र पूर्वं प्रतिबिम्बकल्पं काव्यवस्तु परिहर्तव्यं सुमतिना, यतः तत् अन्यात्मतात्विक शरीरशून्यं। तदनन्तरम् आलेख्यप्रख्यम् अन्यसाम्यं शरीरान्तरयुक्तमपि तुच्छात्मत्वेन त्यक्तव्यं। तृतीयं तु विभिन्नकमनीयशरीरसद्भावे सति ससंवादमपि काव्यवस्तु न त्यक्तव्यं कविना। न हि शरीरी शरीरिणाम् अन्येन सदृशोऽपि एक एवेति शक्यते वक्तुं। कविस्तत्र तेषु अन्यसादृश्येषु पूर्वं प्रथमं प्रतिबिम्बरूपं यत्सादृश्यं तत्तु अविद्यमानो अन्यः पूर्वकविनिबद्धातिरिक्त आत्मा स्वरूपं स्वभावो वा यस्य तादृशं पृथक् शरीररहितं भवति। तदनन्तरं द्वितीयम् आलेख्याकारवत् यत्सादृश्यं तद्धि तुच्छो निःसार आत्मा स्वरूपं यस्य तथाविधं साकारम् अपि निःसारं भवति। एतद्द्वयमपि त्यजेत् इति शेषः। तृतीयं तु तुल्यदेहिवत् यत्सादृश्यं तत्तु प्रसिद्धः पूर्वप्रख्यातः आत्मा स्वरूपं यस्य तादृक् भवति।
तदन्यसाम्यं न त्यजेत् न परिहरेत् एतदेव वृत्तौ स्फुटीकृतम् अस्ति तत् सुस्पष्टम्। एतदेवोपपादयितुम् उच्यते आत्मनोऽन्यस्य सद्भावे पूर्वस्थित्यनुयाय्यपि वस्तु भातितरां तन्व्याः सशिच्छायामिवाननं। तत्त्वस्य सारभूतस्य आत्मनः सद्भावे पूर्वस्थित्यनुयाय्यपि वस्तु भातितरां पुराणरमणीयच्छायानुगृहीतं हि वस्तु शरीरवत् परां शोभां पुष्यति न तु पुनरुक्तत्वेन अवभासते। तन्व्याः सशिच्छायामिव आननम्। एतदेव तृतीयं यत् सादृश्यं तस्य अत्याज्यत्वम् उपपादयितुं संगमयितुं समर्थयितुम् उच्यते। अन्यस्य वाच्यादितरस्य तत्त्वस्य सारभूतस्य आत्मनः रसादिरूपव्यङ्ग्यस्य सद्भावे सति पूर्वस्थितिः पूर्वकविवर्णितां परम्पराम् अनुयाति अनुकरोति इत्येवं शीलमपि वस्तु नवीनकविनिबद्धोऽर्थः तन्व्या लावण्यवत्या अङ्गनायाः सशिच्छायं चन्द्रानुहारि आननमिव मुखमिव भातितरां नितरां शोभते। एवं तावत् संवादानां समुदायरूपाणां वाक्यार्थानां विभक्ताः सीमानः पदार्थरूपाणां च वस्त्वन्तरसदृशानां काव्यवस्तूनां नास्त्येव दोष इति प्रतिपादयितुम् उच्यते। अक्षरादिरचनेव योज्यते यस्त्र वस्तुरचना पुरातनी नूतने स्फुरति काव्यवस्तुनि व्यक्तमेव खलु सा न दुष्यति। न हि वाचस्पतिनापि अक्षराणि पदानि वा कानिचित् अपूर्वाणि घटयितुं शक्यन्ते। तानि तु तान्येवोपनिबद्धानि न काव्यादिषु नवतां विरुध्यन्ति। तथैव पदार्थरूपाणि श्लेषादिमयानि अर्थतत्त्वानि। एवम् इत्थं ससंवादानां संवादेन इतरसादृश्येन सहितानां विभक्ताः सीमानः मर्यादाः दोषः पूर्वसादृश्यात् पुनरुक्तिदोषः यत्र यस्मिन् काव्ये नूतने अभिनवे काव्यवस्तुनि काव्यार्थे स्फुरति चमत्कारम् आदधाति सति अक्षराणां वर्णानाम् आदिग्रहणात् पदानां च रचनैव पुरातनी वस्तुरचना पदार्थयोजना निबध्यते। सा खलु तादृशी वस्तुयोजना व्यक्तं निश्चितं न दुष्यति नैव दोषमयी भवति। न हि वाचस्पतिना अपि अक्षराणि पदानि कानिचित् अपूर्वाणि घटयितुं शक्यन्ते। श्लेषादिमयानि श्लेषाद्यलङ्काररूपार्थ धर्मयुतानि अर्थतत्त्वानि अर्थाख्याः श्रेष्ठोंशाः तथा हि गुणहरि द्विज शिली मुखादि शब्दाः श्लेषघटनायामेव चन्द्रकमलादि शब्दाः उपमानघटनायां प्राचीनैः उपयुक्ता अपि आधुनिकैः उपयुज्यन्ते। तस्मात् यदपि तदपि रम्यं यत्र लोकस्य किञ्चित् स्फुरितमिदमितीयं बुद्धिरभ्युज्जिहीते अनुगतमपि पूर्वच्छाया वस्तु तादृक् सुकविरूपनिबध्नन् निन्दतां नोपयाति। इदानीं विषयसङ्ग्रहः प्रस्तूयते। एवं प्रकारेण आनन्दवर्धनाचार्येण ध्वन्यालोकस्य चतुर्थोद्योते संवादं निरूप्य कवेः प्रतिभां च निरूप्य ध्वनेः वैशिष्ट्यं प्रतिपादितं। तेन प्रतिपादितं यत् यदि प्रतिभा वर्तते तर्हि ये नवीनाः कवयः तेपि पुरातनमपि वस्तु गृहीत्वा ततोपि रमणीयतरं काव्यं कर्तुं प्रभवन्ति। एवं प्रकारेण प्रतिभाबलात् काव्यार्थानन्त्यं तेन प्रदर्शितं। तेन ग्रन्थान्ते प्रोक्तं यत् सत्काव्यतत्त्वनयवर्त्म चिरप्रसुप्त कल्पं मनः सुपरिपक्वधियां यदासीत् तद्व्याकरोत् सहृदयोदयलाभहेतो रानन्दवर्धन इति प्रतिताभिधानः। अनेन खलु पद्येन
प्रायः तेषां नामग्रहणात् आनन्दवर्धनेन कारिकापि कृता, वृत्तिपि रचिता एवं प्रतिपादयन्ति समीक्षकाः। श्रीराजानक आनन्दवर्धनाचार्य विरचिते ध्वन्यालोके चतुर्थोद्योतः अतीव प्रसिद्धः। सम्पूर्णस्य ध्वन्यालोकस्य वैशिष्ट्यं प्रतिपादयितुमेव इमम् अन्तिमं पद्यं तेन रचितं। सत्काव्यतत्त्वस्य ध्वनिनामकस्य यन्नय वर्त्म न्यायमार्गः तद्यत्परिपक्वधियां परिणतबुद्धीनां विदग्धानां मनसु एव चिरात् बहोः कालात् प्रसुप्तकल्पं प्रसुप्तप्रायम् आसीत्, न तु वाणिषु स्फुरितं। सहृदयोदयलाभहेतोः प्रथमायां कारिकायां यथोक्तं प्रतिज्ञावाक्यार्थमिव सहृदये मनः प्रीतये सहृदयेषु काव्यानुभूतौ ध्वनितत्त्वस्यापि उदयः स्यात्। एतदर्थं नूतनं काव्यस्यास्य लोकोत्तराह्लादतत्त्वम् अनुभवन्तीत्यर्थः। आनन्दवर्धनः इति प्रथिताभिधानः यथा राजशेखरेणोक्तं ध्वनिनातिगभीरेण काव्यतत्त्वनिवेशिना आनन्दवर्धनः कस्य नासीदानन्दवर्धनः। अथ च कल्हणकविना स्वस्यां कृतौ राजतरङ्गिण्यां प्रत्यपादि मुक्ताकणः शिवस्वामी कविरानन्दवर्धनः प्रथां रत्नाकरश्चागात् साम्राज्यवन्तिवर्मणः। आनन्दवर्धनः इति प्रथितं विश्रुतम् अभिधानं नाम यस्य सः स्वनामग्रहणं संभावनाप्रत्ययोत्पादनमुखेन श्रोतॄणां प्रवृत्त्यङ्गम् इति ध्वन्यालोकलोचनकारः अभिनवगुप्तः तद्वर्त्म मार्गं व्याकृत्य प्रादर्शयत्। एवं प्रकारेण आनन्दवर्धनाचार्येण नूतनो हि अयं ध्वनिमार्गः प्रदर्शितः। स च मार्गः सुतरां तेन च प्रतिष्ठापितः इति। एवं प्रकारेण 8 पाठेषु ध्वन्यालोकस्य सम्पूर्णं विवरणं भवद्भिः श्रुतम्। अस्माकं इयं सम्भावना यत् ध्वन्यालोकस्य विवेचनेन ध्वन्यालोकस्य ज्ञानेन भवतां समीक्षणशक्तिः नितरां वर्धिता भविष्यति। इदानीं प्रायः सर्वेपि समीक्षकाः ध्वन्यालोकस्य सिद्धान्तम् आधारीकृत्य काव्यानि समीक्षन्ते। अस्माकं विश्वासः वर्तते भवतामपि मार्गः समीक्षणात्मकोऽयं मार्गः नितराम् उज्ज्वलः भविष्यति इति अस्माकम् आशा। धन्यवादः।